देवदेवम् अनन्तं पुरुषोत्तमम् सुवर्णाम सहस्रेण पुरुषः सततोदितः तमेव चार्चय नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् सुवर्णमस्य च यजमानस्त्वमेव च अनादिजनं विष्णुं सर्वलोकमहेशं सुवर्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवम् एष मे सर्वधर्माणां धर्मोऽधिधर्मो मतः यद्भक्त्या पुण्डरीकाक्षं सवैरच्यनुतः सह परमं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिरुजानमयं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीसहस्रबहुभाषिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं सर्वलोकैकनाथं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं सर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतमुद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा भूतानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविराट् नेता प्रधानपुरुषेश्वरः